आदिशक्तिरमेयात्मा परमा पावनाकृतिः। अनेककोटिब्रह्माण्डजननी दिव्यविग्रहा क्लीङ्गारी केवला गुह्या कैवल्यपददायिनी। त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्तिस्त्रिदशेश्वरी। त्र्यक्षरी दिव्यगन्धाढ्या सिन्दूरतिलकाञ्चिता। उमा शैलेन्द्रतनया गौरी गन्धर्वसेविता। विश्वगर्भा स्वर्णगर्भा अवरदा वागदीश्वरी। ध्यानगम्या अपरिचेद्या ज्ञानदा ज्ञानविग्रहा। सर्ववेदान्तसंवेद्या सत्यानन्दस्वरूपिणी। लोपामुद्रार्चिता लीला क्लुप्तब्रह्माण्डमण्डला। अदृश्यादृश्यरहिता विज्ञात्रिवेद्यवर्जिता। योगिनी योगदा योग्या योगानन्दयुगन्धरा। इच्छाशक्तिज्ञानशक्तिक्रियाशक्तिस्वरूपिणी। सर्वाधारा सुप्रतिष्ठा सत्सद्रूपधारिणी। अष्टमूर्तिरजा जेत्री लोकायात्रा विधायिनी। एकाकिनी भूमरूपा निर्द्वैता द्वैतवर्जिता। अन्नदा वसुधा वृद्धा ब्रह्मात्मैक्यस्वरूपिणी। सती ब्राह्मणी ब्राह्मी ब्रह्मानन्दबलिप्रिया। भाषारूपा बृहत्सेना भावा भावविवर्जिता। स्वाराध्या शुभकरी शोभना सुलभा गतिः। राजराजेश्वरी राज्यदायिनी राज्यवल्लभा। राजत्कृपा राजपीठनिवेशितनिजाश्रुता। राज्यलक्ष्मी कोशनाथा चतुरङ्गबलेश्वरी। साम्राज्यदायिनी सत्यसन्धा सागरमेखला। दीक्षिता दैत्यशमनी सर्वलोकवशङ्करी। सर्वार्थदात्री सावित्री सच्चिदानन्दरूपिणी। देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी। सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी। सर्वोपाधिविनिर्मुक्ता सदा शिवपतिव्रता। सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी। कुलोत्तीर्णा भगाराध्या माया मधुमती मही। गणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया। स्वतन्त्रा सर्वतन्त्रेशी दक्षिणामूर्तिरूपिणी। सनकादिसमाराध्या शिवज्ञानप्रदायिनी। चित्कला आनन्दकलिका प्रेमरूपा प्रियङ्करी। नामपारायणप्रीता नन्दिविद्यानटेश्वरी। मिथ्या जगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी। लास्यप्रियालयकरी लज्जारम्भादिवन्दिता। भवदा वसुधा वृष्टिपापारण्यदवानला। दौर्भाग्यतूलवातूला जराध्वान्तरविप्रभा। भाग्याब्धिचन्द्रिका भक्तचित्तकेकिघनाघना। रोगपर्वतदम्भोलिर्मृत्युदारुकुठारिका। महेश्वरी महाकाली महाग्रासा महाशना। अपर्णा चण्डिका चण्डमुण्डासुरनिषूदिनी। क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी। त्रिवर्गदात्री सुभगा त्र्यम्बका त्रिगुणात्मिका। स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः। ओजोवती द्युतिधरा यज्ञरूपा प्रियव्रता। दुराराध्या दुराधर्षा पाटली कुसुमप्रिया। महती मेरुनिलया मन्दारकुसुमप्रिया। वीराराध्या विराड्रूपा विरजा विश्वतोमुखी। प्रत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणी। मार्ताण्डभैरवाराध्या मन्त्रिणी न्यस्त्यराज्यदूः। त्रिपुरेश्वरी जयत्सेना निस्त्रैगुण्या परापरा। सत्यज्ञानानन्दरूपा सामरस्य परायणा। कपर्दिनी कलामाला कामदुःकामरूपिणी। कलानिधि काव्यकला रसज्ञा रससेवदिः। पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा। परञ्ज्योति परन्धाम परमाणुपरात्परा। पाशहस्ता पाशहन्त्री परमन्त्रविभेदिनी। मूर्ता अमूर्ता अनित्यतृप्ता मुनिमानसहंसिका। सत्यव्रता सत्यरूपा सर्वान्तर्यामिणी सती। ब्रह्माणि ब्रह्मजननी बहुरूपा बुधार्चिता। प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः। प्राणेश्वरी प्राणदात्री पञ्चाशत्पीठरूपिणी। विशृङ्खला विविक्तस्था वीरमाता वियत्प्रसूः। मुकुन्दा मुक्तिनिलया मूलविग्रहरूपिणी। भावज्ञा भवरोगग्नि भवचक्रप्रवर्तिनी। छन्दसारा शास्त्रसारा मन्त्रसारा तलोदरी। उदारकीर्तिरुद्धाम वैभवावर्णरूपिणी। जन्म मृत्युजरातप्त जनविश्रान्तदायिनी। सर्वोपनिषदुत्कृष्टा शान्त्यतीतकलात्मिका। गम्भीरा गगनान्दस्ता गर्विता गानलोलुपा। कल्पनारहिता काष्ठा अकान्ता कान्तार्धविग्रहा। कार्यकारणनिर्मुक्ता कामकेलितरङ्गिता। कनत्कनकताडङ्गा लीला विग्रहधारिणी। अजाक्षय विनिर्मुक्ता मुक्ता क्षिप्रप्रसादिनी। अन्तर्मुखसमाराध्या बहिर्मुखसुदुर्लभा। त्रयी त्रिवर्गनिलया त्रिस्ता त्रिपुरमालिनी। निरामया निरालम्बा स्वात्मा रामा सुधासृतिः। संसारपङ्कनिर्मग्न समुद्धरणपण्डिता। यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी। धर्माधारा धनाध्यक्षा धनधान्यविवर्धिनी। विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी। विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी। अयोनिर्योनिनिलया कूटस्था कुलरूपिणी। वीरगोष्ठिप्रिया वीरा नैष्कर्म्यानादरूपिणी। विज्ञानकलना कल्या विदग्धा बैन्दवासना। तत्त्वाधिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी। सामगानप्रिया सौम्या सदाशिवकुटुम्बिनी। सव्यापसव्यमार्गस्था सर्वापद्विनिवारिणी। स्वस्था स्वभावमधुरा धीरा धीरसमर्चिता। चैतन्यार्घ्यसमाराध्या चैतन्यकुसुमप्रिया। सदोदिता सदा तुष्टा तरुणादित्यपाटला। दक्षिणा दक्षिणाराध्या धरस्मेरमुखाम्बुजा। कौलिनी केवला अनर्घ्यकैवल्यपददायिनी। स्तोत्रप्रिया स्तुतिमती श्रुतिसंस्तुतवैभवा। मनस्विनी मानवती महेशी मङ्गलाकृतिः। विश्वमाता जगद्धात्री विशालाक्षी विरागिणी। प्रगल्भा परमोदारा परामोदा मनोमयी। व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी। पञ्चयज्ञप्रिया पञ्चप्रेतमञ्चाधिशायिनी। पञ्चमी पञ्चभूतेशी पञ्चसङ्ख्योपचारिणी। शाश्वती शाश्वतैश्वर्या शर्मदा शम्भुमोहिनी। धराधरसुधा धन्या धर्मिणी धर्मवर्धिनी। लोकातीता गुणातीता सर्वातीता शमात्मिका। बन्धुगकुसुमप्रख्या बाला लीला विनोदिनी। सुमङ्गली सुखगरी सुवेषाढ्या सुवासिनी। सुवासिन्यर्चनप्रीता आशोभना शुद्धमानसा। बिन्दुतर्पणसन्तुष्टा पूर्वजा त्रिपुराम्बिका। दशमुद्रा समाराध्या त्रिपुरा श्रीवशङ्करी। ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी। योनिमुद्रा त्रिकण्डेशी त्रिगुणाम्बा त्रिकोणगा। अनघा अद्भुतचरित्रा वाञ्छितार्थप्रदायिनी। अभ्यासादिशयज्ञाता षडत्वातीतरूपिणी। अव्याजकरुणामूर्तिरज्ञानध्वान्तदीपिका। आबालगोपविदिता सर्वानुल्लङ्घ्य शासना। श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी। श्रीशिवा शिवशक्त्यैक्यरूपिणी ललिताम्बिका। एवं श्रीललितादेव्या नाम्नां साहस्रकं जगुः।